विद्यानां दक्षिणामूर्तये नमः। श्री गुरुचरणारविन्दाभ्यां नमः। शान्तं पद्मासनस्थं सहस्रमूलं पञ्चवक्त्रं त्रिनेत्रं शूलं भद्रं च खड्गं पद्मविवरं दक्षिणाङ्गे वहन्तं नागं पाशं च गन्धां कमलससितं चाङ्गुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपः कलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे। शिवाभ्याम् अस्तोगत्रिभुवन शिवाभ्यां हृदि पुनः भवाभ्याम् आनन्दस्फुरदनुभवाभ्यां नलिनीयम् वरन्ति शम्भो वत्सलितसलितकिल्बिषरजो धरन्ति श्रीकुल्यासरणिषु फलन्ति विजयताम् दिशन्ति संसारभ्रमणपरितापोपशमनं वसन्ति अच्छेदो कृतभुवि शिवानन्दलहरी। त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलदुरगकारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं शिवालम्बं साम्बं शिवमतिविडम्बं हृदि भजे। सहस्रं वर्तन्ते